ॐ स्वात्मेन्त्वा स्वातुना तीव्रेण अमृतामृतेन मधुमतीम् मधुमता सृजामि सकम् सोमेन सोमोऽस्त्यश्विभ्याम् पच्यस्व सरस्वत्यै पच्यस्व इन्द्राय सुत्राम्णे पच्यस्व परीतोषिञ्चता सुतम् सोमो य उत्तमगुम् हविः दधन्वाजो नर्यो अप्सन्तरा सुषावसो ममद्रिभिः पुनातु ते परिसृतम् सोमगुम् सूर्यस्य दुहिता वारेण शश्वतातना वायुः पूतः पवित्रेण प्राङ्क्षोमो अतिद्रुतः इन्द्रस्य युज्यः सखा वायुः पूतः पवित्रेण प्रत्यङ्क्षोमो अतिद्रुतः इन्द्रस्य युज्यः सखा ब्रह्मक्षत्रम् पवते तेज इन्द्रियम् सुरया सोमः सुत आसुतो मदाय शुक्रेण देवदेवताः पिपृग्धि रसेनान्नम् यजमानाय धीः कुविदङ्गयवमन्तो यवञ्चित् यथा दान्त्यनुपूर्वम् वियूय इहेहैषाम् कृणुत भोजनानि ये बर्हिषो नमो वृक्तिम् न जग्मुः उपयामगृहीतोऽस्यश्विभ्याम् त्वाजुष्टम् गृह्णामि सरस्वत्या इन्द्राय सुत्राम्णे एष तेजो निस्तेजसे त्वा वीर्याय त्वा बलाय त्वा तेजोऽसि तेजो मयि धेहि वीर्यमसि वीर्यम् मयि धेहि बलमसि बलम् मयि धेहि नानाहिवान् देवहितकुम् सदः कृतम् मासकुम् सृक्षाथाम् परमे व्योमन् सुरा त्वमसि शुष्मिणी सोम एषः माहिगुंसे स्वाञ्योनिमाविशन् उपयामगृहीतोऽस्याश्विनम् तेजः सारस्वतम् वीर्यम् ऐन्द्रम् बलम् एष तेजो निर्मोदायत्वा आनन्दायत्वा महसेत्वा ओजोऽस्योजो मयि धेहि मन्यरसि मन्यम् मयि धेहि महोऽसि महो मयि धेहि सहोऽसि सहो मयि धेहि या व्याघ्रम् विशूचिका उभौ वृकम् च रक्षति श्येनम् पतत्रिणकुंसि गुंहम् सेमम् पात्वगुंहसः सम्पृतस्थसम्मा भद्रेण पृङ्क्ता विपृतस्थविमा पात्मना पृङ्क्ता सोमो राजामृतकुम् सुतः प्रजीषेणाजहान्मृत्युम् ऋतेन सत्यमिन्द्रियम् विपानकुम् शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदम् वयोमृतम् मधु सोममद्भ्योऽव्यपिबत् छन्दसाहकुम् सश्रुतिषत् ऋतेन सत्यमिन्द्रियम् अद्भ्यः क्षीरम् व्यपिबत् कृङ्गाङ्गिरसो धिया ऋतेन सत्यमिन्द्रियम् अन्नात्परिसृतो रसम् ब्रह्मणा व्यपिबत्क्षत्रम् ऋतेन सत्यमिन्द्रियम् रेतो मूत्रम् विजहाति योनिम् प्रविशदिन्द्रियम् गर्भो जरायुणावृतः उल्बम् जहाति जन्मना ऋतेन सत्यमिन्द्रियम् वेदेन रूपे व्यकरोत् सता सती प्रजापतिः ऋतेन सत्यमिन्द्रियम् सोमेन सोमौ व्यपिबत् सुता सुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियम् दृष्ट्वा रूपे व्याकरोत् सत्यादृते प्रजापतिः अश्रद्धामनृते दधात् श्रद्धागुम् सत्ये प्रजापतिः ऋतेन सत्यमिन्द्रियम् दृष्ट्वा परिसृतो रसम् शुक्रेण शुक्रम् व्यपिबत् पयः सोमम् प्रजापतिः ऋतेन सत्यमिन्द्रियम् विपानकुम् शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदम् पयोमृतम् मधु सुरावन्तम् बर्हिषदकुम् सुवीरम् यज्ञकुम् हिन्वन्ति महिषा नमोभिः प्रधानाः सोमम् दिवि देवतासु
मदेमेन्द्रम् यजमानाः स्वर्गाः यस्ते रसः संहृत ओषधीषु सोमस्य शुष्मः सुरया सुतस्य तेन जिन्न यजमानम् मदेन सरस्वतीमश्विनाविन्द्रमग्निम् यमश्विना नमुचेरासुरादधि सरस्वत्यसनोरिन्द्रियाय इमन्तकुम् शुक्रम् मधुमन्तमिन्दुम् सोमकुम् राजानमिह भक्षयामि यदत्र रिक्तकुम् रसिनः सुतस्य यदिन्द्रो अपि बच्छतीभिः अहम् तदस्य मनसा शिवेन सोमकुम् राजानमिह भक्षयामि पितृभ्यः स्वधाविभ्यः स्वधा नमः पितामहेभ्यः स्वधाविभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधाविभ्यः स्वधा नमः अक्षन्दितरः अमीमदन्तपितरः अतीतपन्दपितरः अमीमृजन्तपितरः पितरः शुन्धध्वम् पुनन्तु मा पितरः सोम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुषा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुषा विश्वमाजुर्व्यश्नवै अग्न आयोगुंषि पवसेऽग्ने पवस्व पवमानः सुवर्जनः पुनन्तु मा देवजनाः जातवेदः पवित्रवद्यत्ते पवित्रमर्चिषि उभाभ्याम् देवसवितर्वैश्वदेवी पुनति ये समानाः समनसः पितरो यमराज्ये तेषाम् लोकस्वधा नमः यज्ञो देवेषु कल्पताम् ये स जाताः समनसः जीवा जीवेषु मामकाः तेषागिश्रेर्मयि कल्पताम् अस्मिन् लोके शतकम् समाः द्वे स्फुरि अशृणवम् पितॄणाम् अहम् देवानामुतमर्त्यानाम् याभ्यामिदम् विश्वमेतत्समेति यदन्तरा पितरम् मातरम् च इदगुम् हविः प्रजननम् मे अस्तु दशवीरगुम् सर्वगणज्ञस्वस्तरे आत्मसनि प्रजासनि पशुसन्यभयसनि लोकसनि अग्निः प्रजाम् बहुलाम् मे करोतु अन्नम् वयोरेतो अस्मासु धत्ता राजस्पोषमिषमोर्जमस्मासु दीधरत्स्वाहा सीसेन तन्त्रम् मनसा मनीषिणः ऊर्णासूत्रेण कवयो वयन्ते अश्विना यज्ञकम् सविता सरस्वती इन्द्रस्य रूपम् वरुणोऽभिषज्यन् तदस्य रूपममृतकुम् शचीभिः तिस्रो दधुर्देवतास्तकुम् रराणाः लोमानि षष्पैर्बहुधा नतोक्मभिः त्वगस्य मागुम् समभवन्नलाजाः तदश्विनाभिषजा रुद्रवर्तनी सरस्वती वयति पेशो अन्तः अस्थिमज्जानम् वासरैः कारोतरेण दधतो गवान् त्वचि सरस्वती मनसा पेशलम् वसु नासत्याभ्याम् वयति दर्शतम् वपुः रसम् परिस्तृता नरोहितम् नग्नहुर्धीरस्तसरन्न वेम पयसा शुक्रममृतम् जनित्रम् सुरजामूत्राज्जनयन्ति रेतः अपामतिम् दुर्मतिम् बाधमानाः ऊवध्यम् वातकुम् सबुवन्तदारात् इन्द्रः सुत्रामाहृदयेन सत्यम् पुरोडाशेन सविता जजान यकृत्क्लोमानम् वरुणोऽभिषज्यन् मतस्ने वायव्यैर्नमिनाति पित्तम् आन्ताणि स्थाली मधुपिन्वमाना गुदापात्राणि सुदुघानधेनुः श्येनस्य पत्रम् न प्लीहाशचीभिः आसन्दीनाभिरुदरम् न माता कुम्भोपनिष्ठुर्जनिता शचीभिः यस्मिन्नग्रेजोऽन्याम् गर्भो अन्तः प्लाशेर्व्यक्तः शतधार उत्सः दुहेन कुम्भेकस्वधाम् पितर्भ्यः
मुखगुंसदस्य शिर इत्सदेन जिह्वा पवित्रमश्विना सगुं सरस्वती चप्पन्नपायुर्भिषगस्य बालः वस्तिर्न शेपो हरसादरस्वी अश्विभ्याम् चक्षुरमृतम् ग्रहाभ्याम् छागेन तेजो हविषाश्रेण पक्ष्माणि गोधूमैः क्वलैरुतानि पेशो न शुक्लमसितम् वसाते अविर्नमेषो नसि वीर्याय प्राणस्य बन्धामृतो ग्रहाभ्याम् सरस्वत्युपवाकैर्व्यानम् नस्यानि बर्हिर्बदरैर्जजान इन्द्रस्य रूपमृषभो बलाय कर्णाभ्यागिश्रोत्रममृतम् ग्रहाभ्याम् यवानबर्हिर्भुवि केसराणि कर्कन्धुजज्ञे मधुसारघम् मुखात् आत्मन्नुपस्थेन वृकस्य लोम मुखेश्मश्रोणिनव्याघ्रलोमम् केशानशीर्षन यशसे श्रियैशिखा सिगुंहस्य लोमत्रिशिरिन्द्रियाणि अङ्गान्यात्मन्भिषजातदश्विना आत्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगुम् शतमानमायुः चन्द्रेण ज्योतिरमृतम् दधाना सरस्वती योन्याम् गर्भमन्तः अश्विभ्याम् पत्नी सुकृतम् बिभर्ति अपागम् रसेन वरुणो न साम्ना इन्द्रज्ञश्रियै जनयन्नप्सुराजा तेजः पशूनागुम् हविरिन्द्रियावत् परिसृता पयसा सारघम् मधु अश्विभ्याम् दुग्धम् भिषजा सरस्वत्या सुताभ्याम् अमृतः सोम इन्दुः मित्रोऽसि वरुणोऽसि समहम् विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्योनामासीद सुषदामासीद मा त्वाहि गुंसेत माहि गुंसेत निशसादधृतव्रतो वरुणः पस्त्यास्वा साम्राज्याय सुक्रतुः देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियै यशसे बलायाभिषिञ्चामि कोऽसि कतमोऽसि कस्मै त्वा कायत्वा सुश्लोका सुमङ्गला सत्यराजा शिरो मे श्रीः यशो मुखम् त्रिषिः केशाश्च श्मश्रूणि राजा मे प्राणोऽमृतम् सम्राट्चक्षुः विराट्श्रोत्रम् जिह्वा मे भद्रम् वाङ्महः मनोमन्युः स्वराड्भामः मोदाः प्रमोदा अङ्गुलीरङ्गानि चित्तम् मे सहः बाहू मे बलमिन्द्रियम् हस्तौ मे कर्मवीर्यम् आत्मा क्षत्रमुरो मम पृष्टेर्मे राष्ट्रमुदरमपुंसौ ग्रीवाश्च श्रोण्यौ ऊरो अरत्नीजानुनि विशो मेऽङ्गानि सर्वतः नाभिर्मे चित्तम् विज्ञानम् पायुर्मे पचितिर्भसत् आनन्दनन्दावाण्डौ मे भगः सौभाग्यम् वसः जङ्घाभ्याम् पद्भ्याम् धर्मोऽस्मि विशिराजा प्रतिष्ठितः प्रतिक्षत्रे प्रतितिष्ठामि राष्ट्रे प्रत्यश्वेषु प्रतितिष्ठामि गोषु
प्रत्यङ्गेषु प्रतिष्ठाम्यात्मन् प्रतिप्राणेषु प्रतिष्ठामि पुष्टे प्रतिद्यावा पृथिव्योः प्रतिष्ठामि यज्ञे त्रया देवा एकादश त्रयस्त्रिपुंशाः सुराधसः बृहस्पतिपुरोहिताः देवस्य सवितुः सवे देवा देवैरवन्तु वा प्रथमा द्वितीयैः द्वितीयास्तृतीयैः तृतीयास्तत्येन सत्यम् यज्ञेन यज्ञो यजुर्भिः यजोगुंषि सामभिः सामान्यर्भिः ऋचो याज्याभिः याज्यावषट्कारैः वषट्कारा आहुतिभिः आहुतयो मे कामान् समर्थयन्तु भूस्वाहा लोमानि प्रयतिर्मम त्वम् आनतिरागतिः पुंसम् उपनतिः वस्वस्थि मज्जाम आनतिः यद्देवादेवहेडनम् देवासश्चक्रमा वयम् अग्निम् तस्मादेन सह विश्वान्मुञ्चत्वगुंहसः यदिति वाजति नक्तम् एनागुंसि चक्रमा वयम् वाजुर्मा तस्मादेन सह विश्वान्मुञ्चत्वगुंहसः यदि जाग्रद्यति स्वप्ने एनागुंसि चक्रमा भयम् सूर्यो मा तस्मादेन सह विश्वान्मुञ्चत्वगुंहसः यद्ग्रामे यदरण्ये यत्सभायाम् यदिन्द्रिये यच्छूद्रे यदर्ये येनश्चक्रमा वयम् यदेकस्याधिधर्मणि तस्या वयजनमसि यदापो अग्निया वरुणेति शपामहे ततो वरुणनो मुञ्च अवभृथनिचङ्कुणनि चेरुरसि निचङ्कुण अवदेवैर्देवकृतमेनो याट् अवमर्त्यैर्मर्त्यकृतम् उरोरानो देवरिषस्पाहि सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुः योऽस्मान् वेष्टि यम् च वयम् विष्मः द्रुपदादिवेन्मुचानः स्विन्नस्नात्वेमलादिव पूतम् पवित्रेणेवाज्यम् आपश्युन्धन्तु मैनसः उद्वयम् तमसस्परि पश्यन्तो ज्योतिरुत्तरम् देवम् देवत्रा सूर्यम् अगन्नज्योतिरुत्तमम् प्रतियुतो वरुणस्य पाशः प्रत्यस्तो वरुणस्य पाशः एधोऽस्येधिषीमहि समिदसि तेजोऽसि तेजोमयि धेहि अपो अन्वचारिषम् रसेन समसृक्ष्महि पयस्वागम् अग्न आगमम् तम् आसगम् सृजवर्चसा प्रजया च धनेन च समापवर्ति पृथिवी समुषाः समुसूर्यः समुविश्वमिदम् जगत् वैश्वानरज्योतिर्भूयासम् विभुङ्कामम् व्यश्नवै भूस्वाहा होता यक्षत्समिधेन्द्रमिडस्पदे नाभा पृथिव्या अधि दिवो वर्ष्मन् समिध्यते ओजिष्ठश्चर्षणी सहान वेत्वाज्यस्य होतर्यज होता यक्षत्तनो न पातम् ऊतिभिर्जेतारमपराजितम् इन्द्रम् देवगुम् सुवर्विदम् पथिभिर्मधुमत्तमैः नराशगुंसेन तेजसा वेत्वाज्यस्य होतर्यज होता यक्षदिडाभिरिन्द्रमीडितम् आजुह्वानममर्त्यम् देवो देवैः सवीर्यः वज्रहस्तः पुरन्दरः वेत्वाज्यस्य होतर्यज होता यक्षद्बर्हिषेन्द्रम् निषद्वरम् वृषभम् नर्यापसम् वसुभिरुद्रैरादित्यैः सयुग्भिर्बर्हिरासदत् वेत्वाज्यस्य होतर्यज होता यक्षदोजो न वीर्यम् स होद्वार इन्द्रमवर्धयन् सुप्रायणा विश्रयन्तामृता वृधः द्वार इन्द्राय मीढुषे प्रियन्त्वाज्यस्य होतर्यज होता यक्षदुषे इन्द्रस्य धेनो सुदुघे मातरौ मही स
स वातरौ न तेजसि वत्समिन्द्रमवर्धताम् वीतामाद्यस्य होतर्यज होता यक्षद्दैव्या होतारा भिषजा सखाजा हविषेन्द्रम् भिषज्यरः कविदेवौ प्रचेतसौ इन्द्राय धत्त इन्द्रियम् वीतामाद्यस्य होतर्यज होता यक्षत्तिस्रो देवीः त्रयस्त्रिधातवोपसः इडा सरस्वती भारती महेन्द्रपत्नीर्हविष्मतीः वियन्द्वाद्यस्य होतर्यज होता यक्षत्वष्टारमिन्द्रम् देवम् भिषजगुम् सुयजम् घृतश्रियम् पुरुरूपकम् सुरेतसम् अघोरिम् इन्द्राय त्वष्टा दधदिन्द्रियाणि वेत्त्वाद्यस्य होतर्यज होता यक्षद्वनस्पतिम् शमितारकम् शतक्रतुम् धियो जोष्टारमिन्द्रियम् मध्वासमञ्जन् पथिभिः सुगेभिः स्वदातिहव्यम् मधुना घृतेन वेत्त्वाद्यस्य होतर्यज होता यक्षदिन्द्रग्स्वाहाद्यस्य स्वाहामेतसः स्वाहास्तोकानाम् स्वाहा स्वाहाकृतीनाम् स्वाहा हव्यसूक्तीनाम् स्वाहा देवागम् आज्यपान् स्वाहेन्द्रगम् होत्राज्जुषाणाः इन्द्र आद्यस्य वियन्दो होतर्यज समिद्ध इन्द्र उषसामनीके पुरोरुचा पूर्वकृद्वावृधानः त्रिभिर्देवैस्त्रिगुंशता वज्रबाहुः जघानवृत्रम् विदुरोपपार नराशकुंसः प्रतिशोरो मिमानः तनो न पात्प्रतियज्ञस्य धाम गोभिर्वपावान्मधुना समञ्जन् हिरण्यैश्चन्द्रे यजति प्रचेताः ईडितो देवैर्हरिवागम् अभिष्टिः आजुह्वानो हविषा शर्धमानः पुरन्दरो मघवान् वज्रबाहुः आयातु यज्ञमुपनो जुषाणः जुषाणो बर्हिर्हरिवान्न इन्द्रः प्राचीनकुंसीदत्प्रदिशा पृथिव्याः उर्व्यजाः प्रथमानग्रस्योनम् आदित्यै रक्तम् वसुभिः सजोषाः इन्द्रम् दुरः कपश्यो धावमानाः वृषाणम् यन्तु जनयः सुपत्नीः द्वारो देवीरभितो विश्रयन्ताम् सुवीरावीरम् प्रथमानामहोभिः उषासानक्ता बृहते बृहन्तम् पयस्वते सुदुघेशो रमिन्द्रम् पेशस्वती तन्तुना संयजन्ते देवानाम् देवम् यजतस्तु रुक्मे दैव्यामिमाना मनसा पुरुत्रा होताराविन्द्रम् प्रथमा सुवाचा मूर्धनयज्ञस्य मधुना दधाना प्राचीनम् ज्योतिर्हविषा प्रधातः तिस्रो देवेर्हविषा वर्धमानाः इन्द्रम् जुषाणा वृषणन्न पत्नीः अच्छिन्नन्तम् वयसा सरस्वती इडा देवी भारती विश्वतोर्तिः त्वष्टा दधतीन्द्राजशुष्मम् अपातो तिष्ठुर्यशसे पुरोणि वृषाय जन्वृषणम् भूरिरेताः मूर्धनयज्ञस्य समनक्तु देवान् वनस्पतिरवसृष्टो न पाशैः मन्यासमञ्जञ्छमिता न देवः इन्द्रस्य हव्यैर्जठरम् प्रणानः स्वदातिहव्यम् मधुना घृतेन स्तोकानामिन्दुम् प्रतिशूर इन्द्रः वृषायमाणो वृषभस्तुराशाट् घृतपृषा मधुना हव्यमुन्वन् मूर्धनयज्ञस्य जुषतागस्वाहा आचर्षणि प्राविवेशयन्मा पुंसध्रीचेः सत्यमित्तन्नत्वा वागुम् अन्यो अस्ति इन्द्रदेवो न मर्त्यो ज्यायान् अहन्नहिम् परिशयानमर्णः अवासृजोपो अच्छासमुद्रम् प्रससाहिषे पुरुहूतशत्रून् ज्येष्ठस्ते शुष्म इह रातिरस्तु इन्द्राभरदक्षिणेनावसूनि पतिः सिन्धूनामसि रेवतीनाम्
सशेवृधमधिधाद्युम्नमस्मे महि क्षत्रम् जनाषाडिन्द्रतव्यम् रक्षा च नो मघो नः पाहि सूरीन् राये च नः स्वपत्या इषेधाः एवम् बर्हिरिन्द्रकुम् सुदेवम् देवैः वीरवत्स्तीर्णम् वेद्यामवर्धयत वस्तोर्भृतम् प्राक्तोर्भृतम् राजा बर्हिष्मतोऽत्यगात् वसुवने वसुधेयस्य वेतुयजा देवेर्द्वार इन्द्रकुम् सङ्घाते विड्वेर्यामन्नवर्धयन् आवत्सेन तरुणेन कुमारेण च मीलिता अपार्पाणम् रेणुककाटन्नुदन्ताम् वसुवने वसुधेयस्य वियन्तु यजा देवे उषासानक्ता इन्द्रम् यज्ञे प्रयत्यह्वेताम् दैवीर्विशः प्रायासिष्टाम् सुप्रीते सुधिते अभूताम् वसुवने वसुधेयस्य वेताम् यजा देवी जोष्ट्री वसुधिति देवमिन्द्रमवर्धताम् अयाव्यन्याघाद्वेषागुंसि आन्यावाक्षेद्वसुवार्याणि यजमानाय शिक्षिते वसुवने वसुधेयस्य वेताम् यजा देवी ऊर्जाहुति दुघे सुदुघे पयसेन्द्रमवर्धताम् इषमूर्जमन्या वा आक्षेत् सग्धिकुम् सपेति मन्या नवेन पूर्वम् दजमाने पुराणेन नवम् अधारामूर्जमूर्जाहुते वसुवार्याणि यजमानाय शिक्षिते वसुवने वसुधेयस्य वीताम् यजा देवादैव्याहोतारा देवमिन्द्रमवर्धताम् हताघशकुम् सापाभाष्टाम् वसुवार्याणि यजमानाय शिक्षितौ वसुवने वसुधेयस्य वेताम् यजा देवेस्तिस्रस्तिस्रो देवीः पतिमिन्द्रमवर्धयन् अस्पृक्षद्भारती दिवम् रुद्रैर्यज्ञकुम् सरस्वती इडा वसुमते गृहान् वसुवने वसुधेयस्य वियन्तु यजा देव इन्द्रो नराशकुंसः त्रिवरूथस्त्रिबन्धुरः देवमिन्द्रमवर्धयत शतेन शितिपृष्ठानामाहितः सहस्रेण प्रवर्तते मित्रावरुणेदस्य होत्रमर्हतः बृहस्पतिस्तोत्रम् अश्विनाध्वर्यवम् वसुवने वसुधेयस्य वेतु यजा देव इन्द्रो वनस्पतिः हिरण्यपर्णो मधुशाखः सुपिप्पलः देवमिन्द्रमवर्धयत दिवमग्रेणाप्रात् आन्तरिक्षम् पृथिवीमदृगुंहीत वसुवने वसुधेयस्य वेतु यजा देवम् बर्हिर्वारितीनाम् देवमिन्द्रमवर्धयत स्वासस्थमिन्द्रेणासन्नम् अन्या बर्हि गष्यभ्यभूत् वसुवने वसुधेयस्य वेतु यजा देवो अग्निस्विष्टकृत देवमिन्द्रमवर्धयत स्विष्टम् कुर्वन् स्विष्टकृत स्विष्टमद्य करोतु नः वसुवने वसुधेयस्य वेतु यजा होतायक्षत्समिधाग्निमिडस्पदे अश्विनेन्द्रकुम् सरस्वतीम् अजोधूम्रो न गोधूमैः क्वलैर्भेषजम् मधुषष्ट्रैर्न तेज इन्द्रियम् पयः सोमः परिसृता घृतम् मधु वियन्द्वाज्यस्य होतर्यजा होतायक्षत्तनो न पात्सरस्वती अविर्मेषो न भेषजम् पथा मधुमताभरन् अश्विनेन्द्राय वीर्यम् बदरैरुपवाकाभिर्भेषजन्तोऽग्मभिः पयः सोमः परिसृता घृतम् मधु वियन्ताज्यस्य होतर्यजा होतायक्षन्नराशकुम् सन्ननग्नहुम् पतिकुम् सुरायै भेषजम् मेषः सरस्वतीभिषक रथो न चन्द्र्यश्विनोर्वपा इन्द्रस्य वीर्यम् बदरैरुपवाकाभिर्भेषजन्तोऽग्मभिः पयः सोमः परिसृता घृतम् मधु वियन्ताज्यस्य होतर्यजा होतायक्षदिडेडित आजुह्वानः सरस्वतीम्
इन्द्रम् बलेन वर्धयन् ऋषभेण कवेन्द्रियम् अश्विनेन्द्राय वीर्यम् यवैः कर्कन्धुभिः मधुराजैर्नरासरम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्क्यज होतायक्षद्बर्हिः स्तुष्टरीमोर्णम् रताः भिषङ्ना सत्या भिषजाश्विनाश्वा शिशुमती भिषड्धेनुः सरस्वती भिषड्दुह इन्द्राय भेषजम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्क्यज होतायक्षद्दुरो दिशः कवश्यो न व्यचस्वतीः अश्विभ्यान्न दुरो दिशः इन्द्रो न रोदसी दुघे दुहे कामान् सरस्वती अश्विनेन्द्राय भेषजम् शुक्रम् न ज्योतिरिन्द्रियम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षत्सुपेशसोषे निप्तम् दिवा अश्विना सञ्जानाने समञ्जाते सरस्वत्या तुषिणीन्द्रेण भेषजम् श्येनो न रजसा हृदा पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षद्दैव्या होताराभिषजाश्विना इन्द्रम् न जागृवेदिवानक्तन्न भेषजैः शोषकुम् सरस्वतीभिषक शेषेण दुह इन्द्रियम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षत्तिस्रो देवीर्न भेषजम् त्रयस्त्रिधातवोपसः रूपमिन्द्रे हिरण्ययम् अश्विने डानभारती वाचा सरस्वती मह इन्द्राय दधुरिन्द्रियम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षत्वष्टारमिन्द्रमश्विना भिषजन्न सरस्वतीम् ओजो न ज्योतिरिन्द्रियम् वृको नरभसोऽभिषक यशस्सुरजा भेषजम् श्रियानमासरम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षद्वनस्पतिम् शमितारकुम् शतक्रतुम् भीमन्नमन्युकुम् राजानम् व्याघ्रन्नमसाश्विनाभामम् सरस्वतीभिषक इन्द्राय दुह इन्द्रियम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षदग्निग्ः स्वाहाज्यस्य स्तोकानाम् स्वाहा मेधसाम् पृथक् स्वाहा छाकमश्विभ्याम् स्वाहा मेषकम् सरस्वत्यै स्वाहा ऋषभमिन्द्राय सिंहाय सहसेन्द्रियम् स्वाहाग्निन्न भेषजम् स्वाहा सोममिन्द्रियम् स्वाहेन्द्रकम् सुत्रामाणकम् सवितारम् वरुणम् भिषजाम् पतिम् स्वाहा वनस्पतिम् प्रियम् पाथो न भेषजम् स्वाहा देवागम् आज्यपान स्वाहाग्निगम् होत्राद्युषाण अग्निर्भेषजम् पयः सोमः परिस्तुता घृतम् मधु वियन्त्वाद्यस्य होतर्यज होतायक्षदश्विना सरस्वतीमिन्द्रकुम् सुत्रामाणम् इमे सोमाः सुरामाणः छाकैर्नमेषैर्षभैः सुताः षष्पैर्नतोक्मभिः लाजैर्महस्वन्दः मदामासरेण परिष्कृताः शुक्राः पयस्वन्दोऽमृताः प्रस्थिता वो मधुश्च्युतः तानश्विना सरस्वतीन्द्रः सुत्रामावृत्रः दुषन्ताकम् सौम्यम् मधु पिबन्तु मदन्तु वियन्तु सोमम् होतर्यज समिद्धो अग्निरश्विना तप्तो घर्मो विराट्सुतः दुहे धेनुः सरस्वती सोमकम् शुक्रमिहेन्द्रियम् तनोपाभिषजा सुते अश्विनोभा सरस्वती मध्वारजाकुंसेन्द्रियम् इन्द्राय पथिभिर्बहान् इन्द्रायेन्दुकुम् सरस्वती नराशकुंसेन नग्नहुः
अधातामश्विना मधु भेषजम् भिषजा सुते आजुह्वाना सरस्वती इन्द्रायेन्द्रियाणि वीर्यम् इडाभिरश्विना विषम् समोर्जगुंसगुम् वयम् दधुः अश्विना नमुचे सुतम् सोमगुम् शुक्रम् परिसृता सरस्वती तमाभरत बर्हिषेन्द्राय पातवे कवश्यो न व्यजस्वतीः अश्विभ्यान्न दुरोदिशः इन्द्रो न रोदसी दुघे दुहे कामान् सरस्वती उषासा नक्तमश्विना दिवेन्द्रगुम् सायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा पाहि नक्तगुम् सरस्वती दैव्याहोताराभिषजा पातमिन्द्रगुम् स चासुते तिस्रस्त्रेधा सरस्वती अश्विना भारतीडा तीव्रम् परिसृता सोमम् इन्द्राय सुषवुर्मदम् अश्विना भेषजम् मधु भेषजम् नः सरस्वती इन्द्रे त्वष्टाय शश्रियम् रूपगुम् रूपमधुः सुते ऋतुथेन्द्रो वनस्पतिः शशमानः परिसृता कीलालमश्विभ्याम् मधु दुहे धेनुः सरस्वती गोभिर्न सोममश्विना मासरेण परिष्कृता समधातागुम् सरस्वत्या स्वाहेन्द्रे सुतम् मधु अश्विना हविरिन्द्रियम् नमुचेर्धिया सरस्वती आशुक्रमासुराद्वसु मघमिन्द्राय जभ्रिरे यमश्विना सरस्वती हविषेन्द्रमवर्धयन् स बिभेदबलम् मघम् नमुचावासुरे स च तमिन्द्रम् पशवः स च अश्विनो भा सरस्वती प्रधाना अभ्यनोषत हविषा यज्ञमिन्द्रियम् य इन्द्र इन्द्रियम् दधुः सविता वरुणो भगः स सुत्रामा हविष्पतिः यजमानाय सश्चत सविता वरुणो दधत यजमानाय दाशुषे आदत्तनमुचेर्वसो सुत्रामा बलमिन्द्रियम् वरुणः क्षत्रमिन्द्रियम् भगेन सविता श्रियम् सुत्रामा यशसा बलम् प्रधाना यज्ञमाशत अश्विना गोभिरिन्द्रियम् अश्वेभिर्वीर्यम् बलम् हविषेन्द्रगुम् सरस्वती यजमानमवर्धयन् तानासत्या सुपेशसा हिरण्यवर्तने नरा सरस्वती हविष्मती इन्द्रकर्मसुनोवत ताभिषजा सुकर्मणा सा दुदुधा सरस्वती सवृत्रः शतक्रतुः इन्द्राय दधुरिन्द्रियम् देवम् बर्हिः सरस्वती सुदेवमिन्द्रे अश्विना तेजो न चक्षुरक्ष्योः बर्हिषा दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवेर्द्वारो अश्विना भिषजेन्द्रे सरस्वती प्राणन्न वीर्यन्नसि द्वारो दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवी उषासा वश्विना भिषजेन्द्रे सरस्वती बलम् न वाचमास्ये उषाभ्याम् दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवी जोष्ट्रे अश्विना सुत्रामेन्द्रे सरस्वती श्रोत्रम् न कर्णयोर्यशः जोष्ट्रेभ्याम् दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवी ऊर्जाहुति दुघे सुदुघे पयसेन्द्रगम् सरस्वत्यश्विनाभिषजावत शुक्रम् न ज्योतिस्तनजोराहुति धत्त इन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवा देवानाम् भिषजा होताराविन्द्रमश्विना वषट्कारैः सरस्वती विषिन्न हृदये मतिम् होतृभ्याम् दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवीस्तिस्रस्तिस्रो देवीः
सरस्वत्यश्विना भारतीडा शोषन्नमध्येनाभ्याम् इन्द्राय दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देव इन्द्रो नराशकुंसः त्रिवरूथः सरस्वत्याश्विभ्यामीयते रथः रेतो न रूपममृतम् जनित्रम् इन्द्रायत्पष्टा दधतीन्द्रियाणि वसुवने वसुधेयस्य वियन्तु यजा देव इन्द्रो वनस्पतिः हिरण्यपर्णो अश्विभ्याम् सरस्वत्याः सुपिप्पलः इन्द्राय पच्यते मधु ओजो न ज्योतिमृषभो न भामम् वनस्पतिर्नो दधतीन्द्रियाणि वसुवने वसुधेयस्य वियन्तु यजा देवम् बर्हिर्वारितीनाम् अध्वरेस्तीर्णमश्विभ्याम् ऊर्णम् रदाः सरस्वत्याः स्योनमिन्द्रते सदः ईशायै मन्युकम् राजानम् बर्हिषा दधुरिन्द्रियम् वसुवने वसुधेयस्य वियन्तु यजा देवो अग्निस्विष्टकृत देवान् यक्षद्यथा यथम् होताराविन्द्रमश्विना वाचा वाचकुम् सरस्वतीम् अग्निकुम् सोमग्गस्विष्टकृत स्विष्ट इन्द्रः सुत्रामासविता वरुणोऽभिषक इष्टो देवो वनस्पतिः स्विष्टा देवा आज्यपाः इष्टो अग्निरग्निना होता होत्रे स्विष्टकृत यशो न दधतीन्द्रियम् ऊर्जमपचितिग्स्वधाम् वसुवने वसुधेयस्य वियन्तु यजा अग्निमद्य होतारमवृणीत अयकुम् सुता सुती यजमानः पचन् पक्तेः पचन् पुरोडाशान् गृह्णन् ग्रहान् बध्नन्नश्विभ्याम् छागकुम् सरस्वत्या इन्द्राय बध्नन् सरस्वत्यैमेषमिन्द्रायाश्विभ्याम् बध्नन्निन्द्राय ऋषभमश्विभ्यागम् सरस्वत्यै सोपस्था अद्य देवो वनस्पतिरभवत् अश्विभ्याम् छागेन सरस्वत्या इन्द्राय सरस्वत्यैमेषेणेन्द्रायाश्विभ्याम् इन्द्राय ऋषभेणाश्विभ्यागम् सरस्वत्यै अक्षग्रस्तान्मेदस्तः प्रतिपचताग्रभीषुः अविवृधन्तग्रहैः अपातामश्विना सरस्वतीन्द्रस्तुत्रामावृत्रः सोमान् सुराम्णः उपो उक्थामदाश्रौद्विमदा अदन् अविवृधन्ताङ्गोषैः त्वामद्यर्ष आऋषेयर्षीणान्नपादवृणीत अयकुम् सुता सुते यजमानः बहुभ्य आसङ्गतेभ्यः एष मे देवेषु वसुभार्यायक्ष्यत इति ताया देवा देवदानान्यदुः तान्यस्मा आचशास्व आचकुरस्व इषितश्च होतरसि भद्रवाच्याज प्रेषितो मानुषः सूक्तराकाय सूक्ता ब्रूहि उशन्तस्त्वा हवामः आनो अग्ने सुकेतुना त्वगुम् सोममहे भगम् त्वगुम् सोम प्रचिकितो मनीषा त्वया हिनः पितरः सोमपूर्वे त्वगुम् सोम पितृभिः संविधानः बर्हिषदः पितर आहम् पितॄन् उपहूताः पितरोऽग्निष्वात्ताः पितरः अग्निष्वात्ता ऋतुमतो हवामहे नराशकुंसे सोमपीथम् य आशुः तेनो अर्वन्तः सुहवा भवन्तो शन्नो भवन्तु द्विपदेशम् चतुष्पदे ये अग्निष्वात्ता येनग्निष्वात्ताः अगुम्होमुतः पितरः सोम्यासः परे वरे मृतासो भवन्तः अधिब्रुवन्तु ते अवन्तुस्मान् वान्यायै दुग्धे जुषमाणाः करम्भम् उदीराणागवरे परे च अग्निष्वात्ता ऋतुभिः संविधानाः इन्द्रवन्तो हविरिदञ्जुषन्ताम् यदग्ने कव्यवाहनत्वमग्न ईडितो जातवेदः मातली कव्यैः एता त्रिपुर्देवत्राजेहमानाः होत्रावृधस्तोमतष्टासो अर्कैः आग्नेया हि सुविदत्रेभिरर्वाङ्
सत्यैः कव्यैः पितृभिर्घर्मसद्भिः अव्यवाहमजरम् पुरुप्रियम् अग्निम् घृतेन हविषा सपर्यन् उपासतम् कव्यवाहम् पितॄणाम् स नः प्रजाम् वीरवतीकुम् समृण्वतो होतायक्षदिडस्पदे समिधानम् महद्यशः सुषमिद्धम् वरेण्यम् अग्निमिन्द्रम् वयोधसम् गायत्रीम् छन्द इन्द्रियम् त्र्यलिङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यदा होतायक्षच्छुरिव्रतम् तनो न पातमुद्भिदम् यम् गर्भमदिर्दधे शुचिमिन्द्रम् वयोधसम् उष्णिहम् छन्द इन्द्रियम् दित्यवाहङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षतीडेन्यम् ईडितम् वृत्रहन्तम् इडाभिरेड्यपुंसः सोममिन्द्रम् वयोधसम् अनुष्टुभम् छन्द इन्द्रियम् त्रिवत्सङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्सुबर्हिषदम् पूषण्वन्तममर्त्यम् सीदन्तम् बर्हिषि प्रिये अमृतेन्द्रम् वयोधसम् बृहतीम् छन्द इन्द्रियम् पञ्चापिङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षद्व्यचस्वतीः सुप्राजनारतावृथः द्वारो देवीर्हिरण्ययैः ब्रह्माण इन्द्रम् वयोधसम् पङ्क्तिम् छन्द इहेन्द्रियम् तुर्यवाहङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्सुपेशसे सुशिल्पे बृहते उभे नक्तोषासा न दर्शते विश्वमिन्द्रम् वयोधसम् पृष्टुभम् छन्द इन्द्रियम् पृष्ठवाहङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्प्रचेतसा देवानामुत्तमम् यशः होतारादैव्या कवी सयुजेन्द्रम् वयोधसम् जगतीम् छन्द इहेन्द्रियम् अनड्वाहङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्पेशस्वतीः तिस्रो देवेर्हिरण्ययैः भारतेर्बृहतेर्महेः पतिमिन्द्रम् वयोधसम् विराजन् छन्द इहेन्द्रियम् धेनुङ्गान्न वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्सुरेतसम् त्वष्टारम् पुष्टिवर्धनम् रूपाणि बिभ्रतम् पृथक् पुष्टिमिन्द्रम् वयोधसम् द्विपदम् छन्द इहेन्द्रियम् उक्षाणङ्गान्न वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षच्छतक्रतुम् हिरण्यपर्णमुत्थिनम् रशनाम् बिभ्रतम् वशिम् भगमिन्द्रम् वयोधसम् ककुभम् छन्द इहेन्द्रियम् वशाम् वेहतङ्गान्न वयोदधत वेत्वाद्यस्य होतर्यजा होतायक्षत्स्वाहाकृतेः अग्निम् गृहपतिम् पृथक् वरुणम् भेषजम् कविम् क्षत्रमिन्द्रम् वयोधसम् अतिच्छन्दसञ्छन्द इन्द्रियम् बृहदृषभङ्गाम् वयोदधत वेत्वाद्यस्य होतर्यजा समिद्धो अग्निः समिधा सुषमिद्धो वरेण्यः गायत्री छन्द इन्द्रियम् प्रियविर्गौर्वयोदधुः तनोनपाच्छुचिव्रतः तनोपाच्च सरस्वती उष्णिच्छन्द इन्द्रियम् दित्यवाग्गौर्वयोदधुः इडाभिरग्निरेड्यः सोमो देवो अमर्त्यः अनुष्टुप्छन्द इन्द्रियम् त्रिवत्सो गौर्वयोदधुः सुबर्हिरग्निः पोषण्वान् स्तेर्नबर्हिरमर्त्यः बृहते छन्द इन्द्रियम् पञ्चाविर्गौर्वयोदधुः दुरो देवेर्दिशो महीः ब्रह्मा देवो बृहस्पतिः पङ्क्तिश्छन्द इहेन्द्रियम् तुर्यवाग्गौर्वयोदधुः उषे जह्वी सुपेशसा विश्वे देवा अमर्त्याः
पृष्टुप्छन्द इन्द्रियम् पृष्ठवाद्योर्वयो दधुः दैव्याहोताराभिषजा इन्द्रेण सयुजायुजा जगति छन्द इहेन्द्रियम् अनड्वान्गौर्वयो दधुः तिस्र इडा सरस्वती भारती मरुतो विशः विराट्छन्द इहेन्द्रियम् धेनुर्गौर्नवयो दधुः प्रष्टातुरीपो अद्भुतः इन्द्राग्ने पुष्टिवर्धना द्विपाच्छन्द इहेन्द्रियम् उक्षायोर्नवयो दधुः शमितानो वनस्पतिः सविता प्रसुबन्धकम् ककुच्छन्द इहेन्द्रियम् वशावेहद्गौर्नवयो दधुः स्वाहा यज्ञम् वरुणः सुक्षत्रो भेषजम् करत् अतिच्छन्दाश्छन्द इन्द्रियम् बृहदृषभोगोर्वयो दधुः वसन्ते नर्तुना देवाः वसवस्त्रिवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहता यशसा बलम् हविरिन्द्रे वयो दधुः वर्षाभिर्ऋतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशौजसा हविरिन्द्रे वयो दधुः शारदे नर्तुना देवाः एकविपुंशरभवस्तुतम् वैराजेन श्रियाश्रियम् हविरिन्द्रे वयो दधुः हेमन्ते नर्तुना देवाः मरुतस्त्रिणवे स्तुतम् बलेन शक्वरेः सहः हविरिन्द्रे वयो दधुः शैशिरे नर्तुना देवाः त्रयस्त्रिगुंशे मृतज्ञस्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रे वयो दधुः देवम् बर्हिरिन्द्रम् वयोधसम् देवम् देवमवर्धयत् गायत्र्या छन्दसेन्द्रियम् तेज इन्द्रे वयो दधत् वसुवने वसुधेयस्य वेतु यजा देवेर्द्वारो देवमिन्द्रम् वयोधसम् देवीर्देवमवर्धयन् उष्णिहा छन्दसेन्द्रियम् प्राणमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वियन्तु यजा देवी देवम् वयोधसम् उषे इन्द्रमवर्धताम् अनुष्टुभा छन्दसेन्द्रियम् वाचमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वीताम् यजा देवी जोष्ट्रे देवमिन्द्रम् वयोधसम् देवी देवमवर्धताम् बृहत्या छन्दसेन्द्रियम् श्रोत्रमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वीताम् यजा देवी ऊर्जाहुते देवमिन्द्रम् वयोधसम् देवी देवमवर्धताम् पङ्क्त्या छन्दसेन्द्रियम् शुक्रमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वीताम् यजा देवादैव्याहोतारा देवमिन्द्रम् वयोधसम् देवा देवमवर्धताम् त्रिष्टुभा छन्दसेन्द्रियम् त्रिषिमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वीताम् यजा देवीस्तिस्रस्तिस्रो देवीर्वयोधसम् पतिमिन्द्रमवर्धयन् जगत्या छन्दसेन्द्रियम् बलमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वियन्तु यजा देवो नराशकुंसो देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् विराजा छन्दसेन्द्रियम् रेत इन्द्रे वयो दधत् वसुवने वसुधेयस्य वेतु यजा देवो वनस्पतिर्देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् द्विपदा छन्दसेन्द्रियम् भगमिन्द्रे वयो दधत् वसुवने वसुधेयस्य वेतु यजा देवम् बर्हिर्पारितीनाम् देवमिन्द्रम् वयोधसम् देवम् देवमवर्धयत् ककुभा छन्दसेन्द्रियम् यश इन्द्रे वयो दधत् वसुवने वसुधेयस्य वेतु यजा देवो अग्निस्त्विष्टकृद्देवमिन्द्रम् वयोधसम् देवो देवमवर्धयत् अतिच्छन्दसा छन्दसेन्द्रियम्
क्षत्रमिन्द्रेव यो दधत वसुवने वसुधेयस्य वेतु यजा हरिः ओम्।